नाम संवत्सरस्य दक्षिणायने शरदृतौ आश्वयुजमासे शुक्लपक्षे दशष्ठां शुभपर्वकाले नवरात्रिपर्वकाले विशेषतः गोपालस्नामाङ्कितसंस्थायाः गोष्ठे सम्पदविवृद्ध्यर्थं विशेषतः यजमानस्य जन्मनक्षत्रे जन्मराशौ जातस्य रामसुब्रह्मणी शर्मणः सर्वारिष्टशान्त्यर्थं रामकृष्णशर्मणः सर्वारिष्टशान्त्यर्थं मुकेश गुप्ता नामधेयस्य सर्वारिष्टशान्त्यर्थं मणिगुप्ता नामधेयस्य सर्वारिष्टशान्त्यर्थं अजय कुमार नामधेयस्य सर्वारिष्टशान्त्यर्थं मलिनक्षेमादी नामधेयस्य सर्वारिष्टशान्त्यर्थं संदीप नामधेयस्य सर्वारिष्टशान्त्यर्थं गीता नाम्याः सर्वारिष्टशान्त्यर्थं अमित उम्रणी नामधेयस्य सर्वारिष्टशान्त्यर्थं अविनाश वंशी नामधेयस्य सर्वारिष्टशान्त्यर्थं श्रीलता नाम्याः सर्वारिष्टशान्त्यर्थं श्रेयस नामधेयस्य सर्वारिष्टशान्त्यर्थं श्रीलक्ष्मी नाम्याः सर्वारिष्टशान्त्यर्थं ओम प्रकाश नामधेयस्य सर्वारिष्टशान्त्यर्थं सुंदर नामधेयस्य सर्वारिष्टशान्त्यर्थं आर.के. वैद्यनाथन नामधेयस्य सर्वारिष्टशान्त्यर्थं श्रीकांत नामधेयस्य सर्वारिष्टशान्त्यर्थं सदाशिव नामधेयस्य सर्वारिष्टशान्त्यर्थं शेखर सुमन नामधेयस्य सर्वारिष्टशान्त्यर्थं प्रशांत नामधेयस्य सर्वारिष्टशान्त्यर्थं बृंदा सुदर्शन नामधेयस्य सर्वारिष्टशान्त्यर्थं नरसिंह सुब्रह्मणी नामधेयस्य सर्वारिष्टशान्त्यर्थं पद्मश्री नाम्याः सर्वारिष्टशान्त्यर्थं राजेशपुरी नामधेयस्य सर्वारिष्टशान्त्यर्थं अनुराधा नाम्याः सर्वारिष्टशान्त्यर्थं सेन्थिल राजनामधेयस्य सर्वारिष्टशान्त्यर्थं श्रीकृष्णन नामधेयस्य सर्वारिष्टशान्त्यर्थं चिन्मया नामधेयस्य सर्वारिष्टशान्त्यर्थं गगन नामधेयस्य सर्वारिष्टशान्त्यर्थं वेंकटेश नामधेयस्य सर्वारिष्टशान्त्यर्थं ज्योति वसंत नामधेयस्य सर्वारिष्टशान्त्यर्थं नंदिनी नाम्याः सर्वारिष्टशान्त्यर्थं मधु नामधेयस्य सर्वारिष्टशान्त्यर्थं अश्विनी नाम्याः सर्वारिष्टशान्त्यर्थं सेन्थिल नामधेयस्य सर्वारिष्टशान्त्यर्थं शिल्पा नाम्याः सर्वारिष्टशान्त्यर्थं वीणा नाम्याः सर्वारिष्टशान्त्यर्थं मोहनराज नामधेयस्य सर्वारिष्टशान्त्यर्थं शिवकुमार नामधेयस्य सर्वारिष्टशान्त्यर्थं स्वाति बालाजी नामधेयस्य सर्वारिष्टशान्त्यर्थं जयवर्धन रेड्डी नामधेयस्य सर्वारिष्टशान्त्यर्थं रम्या नाम्याः सर्वारिष्टशान्त्यर्थं गणपति सुब्रह्मणी शर्मणः सर्वारिष्टशान्त्यर्थं रामप्रकाश नामधेयस्य सर्वारिष्टशान्त्यर्थं त्यागु नामधेयस्य सर्वारिष्टशान्त्यर्थं अलमेलु नाम्याः सर्वारिष्टशान्त्यर्थं रम्या नाम्याः सर्वारिष्टशान्त्यर्थं शरद सुब्रह्मण्या नामधेयस्य सर्वारिष्टशान्त्यर्थं भरतराज नामधेयस्य सर्वारिष्टशान्त्यर्थं अरविंद श्रीकांत नामधेयस्य सर्वारिष्टशान्त्यर्थं नलिनी वरदराजन नामधेयस्य सर्वारिष्टशान्त्यर्थं श्रीनिवास गिरीश नामधेयस्य सर्वारिष्टशान्त्यर्थं अरुण गोपीनाथ नामधेयस्य सर्वारिष्टशान्त्यर्थं नागराज नामधेयस्य सर्वारिष्टशान्त्यर्थं मुरलीधरन नामधेयस्य सर्वारिष्टशान्त्यर्थं पद्मलता नाम्याः सर्वारिष्टशान्त्यर्थं प्रमिला नाम्याः सर्वारिष्टशान्त्यर्थं सुनील कुमार नामधेयस्य सर्वारिष्टशान्त्यर्थं सौभाग्या नाम्याः सर्वारिष्टशान्त्यर्थं कृष्णमूर्ति नामधेयस्य सर्वारिष्टशान्त्यर्थं कामाक्षी नाम्याः सर्वारिष्टशान्त्यर्थं कार्तिक शेखर नामधेयस्य सर्वारिष्टशान्त्यर्थं एसपी ज्योति भगवान नामधेयस्य ज्योति भगवान डिजिटल सीईओ नामांकित संस्थायाः कुट्रलं नामधेयस्य सर्वारिष्टशान्त्यर्थं
प्रियानां याः सर्वार्थशान्त्यर्थं जानकीनां याः सर्वार्थशान्त्यर्थं रेवतीनां याः सर्वार्थशान्त्यर्थं आनन्दीनां याः सर्वार्थशान्त्यर्थं दीपानां याः सर्वार्थशान्त्यर्थं लक्ष्मीनां याः सर्वार्थशान्त्यर्थं उमानां याः सर्वार्थशान्त्यर्थं ललितानां याः सर्वार्थशान्त्यर्थं गायत्री प्रभाकरन् नामधेयस्य गायत्री प्रभाकरन् नामधेयस्य सर्वार्थशान्त्यर्थं गायत्री देवीनां याः सर्वार्थशान्त्यर्थं गौतम नामधेयस्य सर्वार्थशान्त्यर्थं राम नामधेयस्य सर्वार्थशान्त्यर्थं अनुकीर्तीनां याः सर्वार्थशान्त्यर्थं मुत्तु नामधेयस्य सर्वार्थशान्त्यर्थं पंडी नामधेयस्य सर्वार्थशान्त्यर्थं नागराज नामधेयस्य नौरग नामधेयस्य सर्वार्थशान्त्यर्थं प्रकाश नामधेयस्य सर्वार्थशान्त्यर्थं श्रीनिवासन नामधेय श्रवण नामधेयस्य सर्वार्थशान्त्यर्थं धनं नामधेयस्य सर्वार्थशान्त्यर्थं राजश्रीनां याः सर्वार्थशान्त्यर्थं हरणी संपत् कुमार नामधेयस्य सर्वार्थशान्त्यर्थं समस्ता गोपाल्स नामाङ्कित संस्थायाः कार्यकर्तॄणां च दुरन्तराणां च सहकुटुम्बानां क्षेमार्थम् इष्टकाम्यार्थसिद्ध्यर्थं विशेषतः नवरात्रिपर्वकाले लक्ष्मीनारायणस्वरूपेभ्यो समस्त गोदेवता प्रीत्यर्थं यथाशक्ति गणपति नवग्रह समेत समस्त गोदेवता प्रीत्यर्थं लक्ष्मीनारायण पूजनं च करिष्ये समस्त मांगल्यर्थं मांगल्याभिवृद्ध्यर्थं निर्विघ्नता सिद्ध्यर्थं गणपति पूजां करिष्ये गुरु गणपतये नमः।